सर्वभूतहिते रताः क्लेशोऽधिकतलस्तेषाम् अव्यक्तां सक्तचेतसाम् अव्यक्ता हि गतिर्भुक्तं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवानिरचिरात् पार्थ मय्यावेशितचेतसा मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अतच्चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वं सिद्धिमवाप्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वपर्वकत्यागं ततः कुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यास ज्ञानानं ज्ञानविद्यते ज्ञानाकर्मफलत्याग त्यागाच्छान्तिरनन्तरम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 अध्यायः। धन्यवादಗಳು।